प्रसारी परिधूम्र ऊर्ध्व प्रसारी परिधूम्र विधूत रोमा प्रोक्षिप्त वालधिः अवांग मुख घोर घोनः अवांग मुख घोर घोनः तूर्ण प्रदीर्ण जलदः तूर्ण प्रदीर्ण जलदः परिघूर्ण दक्षिणा स्तोत्रून् मुनीन् शिशिरयन् नवतेरिथत्वम् नौ अगेन् लेट् अस् रिपीट् ऊर्ध्व प्रसारि परिधूम्र विधूत रोमा प्रोक्षिप्त वालधिः अवांग मुख घोर घोनः तूर्ण प्रदीर्ण जलदः परिघूर्ण दक्षिणा स्तोत्रून् मुनीन् शिशिरयन् नवतेरिथत्वम् Now let us sing line by line, slowly. ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्षिणा स्तोत्रून् मुनीन् शिशिरयन् नवतेरिथत्वम् Now again let us repeat line by line, slowly. ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्षिणा स्तोत्रून् मुनीन् शिशिरयन् नवतेरिथत्वम् Now let us sing the full sloka, slowly. ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा
प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन् नवतेरिथत्वम्। Now again let us repeat the full sloka slowly. ऊर्ध्वप्रसारि परिधूम्र विदूतरोमा प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन् नवतेरिथत्वम्। Now let us practice how we should sing in the Parayanams. This version will be a little bit faster, okay? ऊर्ध्वप्रसारि परिधूम्र विदूतरोमा प्रोक्षिप्धवालधिः अवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन् नवतेरितत्वम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द गुरुवायूरप्पा चरणम्।